श्री सुदर्शनम् पद्मं माधवं सुन्दरं चक्रराजम् शिशुपालभद्रानामे सुदर्शनम् विमुक्षितानां पदपङ्कजम् जविदेशगमनामङ्गलम् धनुजताण्डवमाधवकारणम् श्रीसुदर्शनमाधवम् शङ्खं सारङ्गशकटहलमरसु गदाकुन्दम् कुन्दमपासनान्दनम् ताण्डवय्यवाच्चक्रवसु सरलतरा ब्रजसुलाभम् कुशागिनी ज्वालाक्यसकिरीटम् ज्वलतरलाभनीभम् देहिनात्मभ्रष्टायतेजम् श्रीप्रज्वाला दमनं भवाय चक्रराज ॐ भूर्भुवस्वः सुदर्शनराजाय नमः आयामे ध्यानार्थे अक्षतपुष्पाणि समर्पयामि ॐ पूजनं ॐ देवतासवेहो पराधावे शिवेनोर्बाहुभ्यां घोषणो हस्ताभ्याम् ॐ दर्शनाय राजाय नमः उदयानि पाचरागमने स्नाने पुनरास्मने जलं समर्पयामि ॐ हरे ओम सहस्राधे रेखा पूर्वाः सहस्राक्षाः सहस्रापाता साधुर्मेघो दरबादवृतलात्यानि
पारे कपराक्षान् गुरुराजातामगणताः तेन देवा अवदयन्तराध्या रेगायस्वामे धत्पुरुकाम्यानाधो कालेधाध्या कलपायान्ना भोगाङ्गीमतिया जेत्ते बाहो उच्यते ब्राह्मणस्य मुखमाश्रितं बाहुनाजन्यः कृतः तादृश्याः पदव्यान् भूयोत्तरो आजायकादान्तरामाकानदोया कश्चक्रो दोन्यो आयायादा श्रोत्राग्रायुष्य परारस्तामोहारगरे राजायता प्राप्या आदेरातारिक्षको देवाद्यमो दामभक्तादा पदव्यामो मध्येवाः श्रोत्रान् मोधालोकान् पावलपायान्ना धत्पुरुषे नमस्कारान् समर्पयामि दक्षिणहस्ते जलमादाय अनेना कृतार्थनेन श्री सुदर्शनः प्रियतां नमः। बोले सुदर्शन भगवान की जय।